हरिः ॐ। ॐ तच्चं यूरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। अतः यजुर्वेदी च पुरुषसूक्तम्। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्युतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतयच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद् विराडजायत विराजो अधिभूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमदो पुरः यत्पुरुषेण हविषाः देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्मयेद्मशरद्दविः सप्तास्यासन् परिदया त्रिसप्तः समिदकृताः देवा यद्यज्ञं तन्वानाः अबद्धन् पुरुषं पशुं तय्यज्ञं बरीहिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संवृतं वृषदाज्यं पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्ता ये केचो भयादतः गावो हजग्निरे तस्माज्जाता जावयः यत्पुरुषं व्यददु कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहू कावूरू पादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यकृत ऊरू तदस्य यद्वैश्यपद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखाद्दिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोदौ समवर्तत पद्भ्यां भूमिमर्दिशश्रोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्युदास्ते धाता पुरस्ताद्यमुदा जहारा शक्रस्प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वान् अमृतह्य भवति नान्यस्पन्दायनाय विद्यते यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यसन् तेहनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूतपृथिव्यैरसाच्च विश्वकर्मण समवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्परस्तात् तमेवं विद्वान् अमृतह्य भवति नान्यस्पन्दा विद्यते यनायः प्रजापतिश्चरति गर्भे अनन्तः अजायमानो बहुधा विजायते। श्रीकृष्णार्पणमस्तु।